हरि ओम् प्रियाः संस्कृतछात्राः, हार्दं स्वागतम्। इदानीं संस्कृतस्य अध्ययनं कुर्मः। प्रप्रथमं प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। भवन्तः सर्वेपि संस्कृताध्ययनं कर्तुं सिद्धाः सन्ति। संस्कृतभाषया सम्भाषणं कर्तुं वयं संस्कृतवाक्यानां प्रयोगं कुर्मः। संस्कृतेन सम्भाषणं कर्तुं प्रप्रथमं शब्दज्ञानम् अथवा पदज्ञानं वयं प्राप्नुमः। यतः संस्कृतवाक्यानि रचयितुं पदानां ज्ञानम् अत्यावश्यकम्। एतानि पदानि उपयुज्य वयं संस्कृतवाक्यानि रचयामः। पदानि कीदृशानि भवन्ति, कति विधानि भवन्ति इति मनसि प्रश्नाः भवन्ति। अस्तु, युष्माकं सन्देहस्य परिहारम् अहं करिष्यामि। संस्कृते पदं भवति त्रिविधं: नामपदं, क्रियापदम्, अव्ययम् इति। नामपदं नाम वयं सुबन्तपदम् इति कथयामः। सुप्रत्ययान्तं पदं भवति। क्रियापदं नाम तिङन्तं पदम् इति वयं संस्कृते कथयामः। अव्ययं भवति यत् व्ययम् अथवा परिवर्तनं न भवति। त्रिषु लिङ्गेषु, सप्तसु विभक्तिषु, त्रिषु वचनेषु, सर्वेषु कालेषु अपि यत् पदं परिवर्तनं न भवति, तादृशं पदम् अव्ययं भवति। नामपदं नाम नौन् इति वयं वदामः। उदाहरणानि पश्यन्तु: रामः, सीता, फलं, वृक्षः, अयोध्या, नेत्रम् इत्यादीनि पदानि भवन्ति। क्रियापदं यत् पदं क्रियां सूचयति तादृशं पदम्। वर्ब, action meaning words: नमति, वदामि, अस्ति, पठसि इत्यादीनि उदाहरणानि सन्ति। अव्ययस्य उदाहरणानि कानि? च, न, अपि, आम्, वा, एव। एतेषां पदानाम् उपयोगं साक्षात् वयं वाक्येषु कर्तुं शक्नुमः। एतस्य इण्डिक्लैनेबल् इति आङ्ग्लभाषायां व्यवहारः अस्ति अव्ययस्य। एतस्य कः अर्थः? छात्राः, अहम् एकम् उदाहरणं दर्शयामि। वयं कषायं पातुम् इच्छामः। We would like to drink कषायं। यदा वयं कषायं पातुम् इच्छामः तदा वयं मातरं वदामः। अम्ब, अहं कषायं पातुम् इच्छामि इति। तदा माता एकस्मिन् चषके उष्णजलम्, अन्यस्मिन् चषके दुग्धं, शर्करां, कषायचूर्णं च पृथक् पृथक् रूपेण यच्छति। तत् वयं सर्वान् पदार्थान् योजयित्वा अस्माकं रुचिम् अवलम्ब्य वयं संयोजनं कृत्वा कषायं निर्माय पातुं शक्नुमः। पुनश्च यदा अम्बा कषायं सा एव स्वयं सज्जीकृत्य सर्वेषां पदार्थानां मेलनं कृत्वा मिश्रणं कृत्वा यच्छति, तदा तादृशकषायपेयम् अस्ति खलु, तत् पातुं योग्यं भवति,
साक्षात् वयं पिबामः। एवमेव नामपदम् अथवा क्रियापदं यद्भवति, यथा अम्बा पृथक् पृथक् रूपेण पदार्थानि यच्छति खलु, तथा एव भवन्ति नामपदानि क्रियापदानि। वयम् अस्माकम् अर्थानुगुणम् अथवा उपयोगानुसारं मूलरूपाणि अथवा प्रत्ययान् उपयुज्य पदनिर्माणं कृत्वा यथा आवश्यकं तथा वयम् उपयोगं कर्तुं शक्नुमः। उदाहरणार्थं रामः, रामौ, रामाः इत्यादि भिन्न भिन्न अर्थेषु वयं पदनिर्माणं कृत्वा उपयोगं कर्तुं शक्नुमः। तथा एव क्रियापदानि अपि तथैव भवन्ति। उदाहरणार्थं नमति अथवा नमसि, नमामि इति यथा वयम् इच्छामः वाक्यानुसारम्, अर्थानुसारं, सन्दर्भानुसारम् उपयोगं कर्तुं शक्नुमः। किन्तु अव्ययं तथा न भवति। यथा माता अथवा अम्बा सर्वं सज्जीकृत्य मिश्रणं कृत्वा कषायपेयं यदा यच्छति तदा वयं साक्षात् पिबामः। नाम पातुं योग्यम् अस्ति, पेयम् अस्ति, नाम सिद्धमस्ति इत्यर्थः। एवम् अव्ययं तथा भवति। एतानि पदानि सिद्धानि भवन्ति। वयं वाक्येषु सन्दर्भानुसारम् एतेषां पदानाम् उपयोगं कुर्मः। अस्तु प्रियाः छात्राः, इदानीम् अत्र पश्यन्तु। वाक्यनिर्माणसमये आरम्भे एकं कर्तृपदं भवति। कर्तृपदस्य निर्माणम् एवं भवति। प्रकृतिः अथवा मूलरूपं भवति। तस्य अन्ते वयं प्रत्ययं योजयित्वा पूर्णपदं कृत्वा उपयोगं कुर्मः। अत्र पश्यन्तु, संस्कृते कर्तृपदानि कीदृशानि भवन्ति इति। प्रथमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि भवन्ति। मध्यमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि भवन्ति। उत्तमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि भवन्ति। वचनमपि त्रिविधमस्ति: एकवचनं, द्विवचनं, बहुवचनमिति। अत्र प्रथमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि कानि? पश्यन्तु। एकवचने सः इति भवति पुंलिङ्गे, स्त्रीलिङ्गे सा इति पदं भवति। तत् इति नपुंसकलिङ्गपदमस्ति। तत्र प्रश्नार्थकचिह्नानि भवन्ति, अर्थात् एतादृशानि नामपदानि बहूनि भवन्ति इत्यर्थः। रामः, कृष्णः, गोविन्दः, चैत्रः, सीता इत्यादीनि बहूनि पदानि अत्र भवन्ति। पुनः द्विवचन क्रियापदेन साकम् उपयुज्यमानानि पदानि तौ, ते, ते इति। पुंलिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे द्विवचनविशिष्टं प्रयोगं वयं कुर्मः संस्कृते। अत्रापि द्विवचनान्तानि पदानि, नामपदानि वयं कर्तृपदरूपेण उपयोगं कर्तुं शक्नुमः। पुनश्च प्रथमपुरुष बहुवचन क्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि कानि? ते, ताः, तानि इत्यादीनि बहूनि। अत्र सः, तौ, ते, सा, ते, ताः, तत्, ते, तानि। एवमेव रामः, रामौ, रामाः, सीता, सीते, सीताः, यानं, याने, यानानि इत्यादि उदाहरणानि अत्र भवन्ति। प्रथमपुरुषविभागः एवमस्ति। प्रथमपुरुषकर्तृपदविभागः। पश्यामः। मध्यमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि कानि? अत्र सन्ति त्वं, युवां, यूयम् इति एतानि पदानि सन्ति। केवलम् एतानि त्रीणि पदानि एव वयं मध्यमपुरुषक्रियापदेन साकम् उपयोगं कर्तुं शक्नुमः। उत्तमपुरुषक्रियापदेन साकम् उपयुज्यमानानि कर्तृपदानि कानि? अहम्, आवां, वयम् इति एतानि, केवलम् एतानि त्रीणि पदानि एव वयम् उत्तमपुरुषक्रियापदेन साकम् उपयोक्तुं शक्नुमः। अत्र एकम् उपायम् अनुसृत्य स्मरणं कुर्मः। यथा प्रथमपुरुषः, आङ्ग्लभाषया
यथा भवन्तः थर्ड पर्सन इति कथयन्ति, संस्कृते प्रथमपङ्क्तौ एव भवति। मध्यमपङ्क्तौ अस्ति मध्यमपुरुषः इति नाम। उत्तमपुरुषः अन्ते भवति। अस्माकं संस्कृते आङ्ग्लभाषायां भवन्तः फर्स्ट पर्सन इति कथयन्ति, प्रथमम् एव भवति, फर्स्ट पर्सन इति भवन्तः वदन्ति। किन्तु संस्कृते फर्स्ट पर्सन नाम वयं प्रथमपङ्क्तौ आगच्छति, प्रथमपुरुषः इति वदामः। तत्र ही शी इट् दे देम् इत्यादि उपयोगं वयं कुर्मः। यथा ते इति पदमस्ति, इट् सौण्ड्स् लैक् दे, अतः सदा स्मरन्तु, ते नाम दे इति किञ्चित् तत्र साम्यमस्ति इति चिन्तयन्तु। पुनः मध्यमपुरुषे मध्ये अस्ति, अतः मध्यमपुरुषः सेकेण्ड् पर्सन् इति भवन्तः वदन्ति। त्वं युवां यूयम् इति, अत्र अन्तिमपदस्य यूयम् इति पदस्य प्रथमवर्णः कः? यू इति अस्ति। यू इति वाय् ओ यु इति ध्वनिः तथा एव अस्ति खलु, इट् सौण्ड्स् द सेम्, वाय् ओ यु। अत्र मध्यमपुरुषे यू इत्यस्मिन् अर्थे पदानि भवन्ति। यू, यू बोथ, यू आल् इति वयं स्वीकर्तुं शक्नुमः यथाक्रमं त्वं युवां यूयम् इत्यस्य। उत्तमपुरुषं पश्यामः। अहम् आवां वयम् इत्यस्ति। अत्र तृतीयं पदमस्ति वयम् इति। वयम् इत्यस्य प्रथमाक्षरमस्ति व इति। व नाम वि इति वयं स्वीकुर्मः। वि इत्यस्य वयम् एवं वदामः WE वि। अस्य कः अर्थः भवति? वि इत्यस्य वि आल्। सो अहम् इत्यस्य ऐ, आवाम् इत्यस्य वि बोथ, वयम् इत्यस्य वि आल् इत्यर्थः बहुवचने। एतत् सम्यक् स्मरन्तु छात्राः। नाम एकवचने कानि पदानि सन्ति कर्तृपदरूपेण, पुनः द्विवचने कानि पदानि सन्ति कर्तृपदरूपेण, बहुवचने कानि पदानि सन्ति कर्तृपदरूपेण इति सदा स्मरन्तु। एकं कोष्ठकं निर्माय सम्यक् अवलोकयन्तु। अग्रे गच्छामः। इदानीं क्रियापदविभागं वयं पश्यामः। कर्तृपदं वयं दृष्टवन्तः, वाक्यस्य आरम्भं वयं दृष्टवन्तः। इदानीं वाक्यं कथम् अन्तं करणीयम् इति पश्यामः। क्रियापदं कथं सिद्धं भवति? धातुः अथवा मूलरूपं भवति, तेन साकं वयं प्रत्ययं योजयामः, तदा पूर्णपदं क्रियापदं सिद्धं भवति। अत्र पुनः प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इति विभागः अहं पूर्वम् उक्तवान् अस्मि। अत्रापि पुनः एकवचनं, द्विवचनं, बहुवचनम् इत्यस्ति। प्रथमपुरुषमध्ये प्रत्ययरूपेण अहं ति, तः, अन्ति इति एकवचनं, द्विवचनं, बहुवचनं दर्शयामि। मध्यमपुरुषे एवं दर्शयामि सि, थः, थ इति। उत्तमपुरुषे अहं दर्शयामि मि, वः, मः। अत्र केवलं परिष्कृतप्रत्ययाः सन्ति। तिङ् प्रत्ययाः, परिष्कृताः तिङ् प्रत्ययाः अत्र सन्ति। पश्यन्तु छात्राः। ति, तः, अन्ति, सि, थः, थ, मि, वः, मः। त्रिवारं वदन्तु, कण्ठपाठः भवति। एतत् बहु आवश्यकमस्ति। यथा पठ इति धातुं भवन्तः स्वीकृत्य योजयन्ति प्रत्ययान्। पठति, पठतः, पठन्ति, पठसि, पठतः, पठथ, पठामि, पठावः, पठामः। अस्माकं क्रियापदानि सिद्धानि सन्ति। इदानीं पश्यन्तु, अत्र एकवचने ति, सि, मि इति प्रत्ययाः सन्ति। द्विवचने तः, थः, वः इति परिष्कृतप्रत्ययाः सन्ति। बहुवचने अन्ति, थ, मः इति परिष्कृतप्रत्ययाः सन्ति। एकवचने ति, सि, मि ह्रस्व इकारान्तवर्णाः सन्ति। द्विवचने विसर्गान्तवर्णाः सन्ति, तः, थः, वः इति। बहुवचने प्रत्येकमपि भिन्नरूपेण अस्ति, अन्ति, थ, मः इति। सदा स्मरन्तु। इदानीं कर्तृपदं पुनः क्रियापदं योजयित्वा वयं वाक्यनिर्माणं कर्तुं प्रयत्नं कुर्मः सुलभरूपेण।
पश्यन्तु, अत्र अहं पूर्वं दर्शितवान् कर्तृपदानि कथं भवन्ति इति दर्शितवान् अस्मि। पश्यन्तु, पुनः एकवारं स्मरन्तु। एकवचनमेवमस्ति, द्विवचनमेवमस्ति, बहुवचनमेवमस्ति इति। इदानीं क्रियापदमपि अहम् इदानीमेव दर्शितवान् खलु। क्रियापदे कथं भवति कोष्टकम् इति सम्यक् अवलोकयन्तु। अत्र वर्णमपि अवलोकयन्तु, पदानि अपि अवलोकयन्तु कथं सन्ति इति। इदानीम् अत्रापि एकवचनं, द्विवचनं, बहुवचनम् इति विभागः अस्ति खलु। वयं कर्तृपदविभागे यत् पदम् आरम्भरूपेण स्वीकुर्मः, वाक्यस्य आरम्भरूपेण, क्रियापदे तादृशः प्रत्ययः एव तत्र भवेत्। नाम तस्मिन् स्थाने यः प्रत्ययः अस्ति सः एव भवेत्। पश्यन्तु, अत्र सः सा तत् इति प्रथमपुरुष एकवचन कर्तृपदमस्ति। क्रियापदं कथं वयम् अन्तं कुर्मः? प्रथमपुरुष एकवचन प्रत्ययान्तं क्रियापदं वयं स्वीकुर्मः। ति इति, पठति इति भवति। सः पठति, सा पठति, तत् पठति, रामः पठति, कृष्णः पठति। पश्यन्तु, एवं वाक्यं सिद्धं भवति। इदानीं द्विवचनं पश्यन्तु। तौ ते ते इत्यस्य अत्र तः इत्यस्ति। तौ पठतः, ते पठतः, ते पठतः, रामौ पठतः, सीते पठतः, बालिके पठतः। एवं वाक्यानि वयं कर्तुं शक्नुमः। पश्यन्तु, इदानीमत्र बहुवचनं विशिष्टं वयं पश्यामः। कर्तृपदं ते ताः तानीति सन्ति। पुनश्च बहुवचने अन्ति इति अन्तं भवेत्। ते पठन्ति, ताः पठन्ति, तानि पठन्ति, बालकाः पठन्ति, बालिकाः पठन्ति, यानानि गच्छन्ति। एवं वाक्यानि वयं कर्तुं शक्नुमः। पुनश्च मध्यमपुरुषे त्वम् इति आरम्भः भवति, वाक्यान्तं सि इति भवेत्। यथा त्वं गच्छसि, त्वं पठसि, त्वं नमसि, एवमेव भवेत्। युवाम् इति द्विवचनविशिष्टं वाक्यं वयं कुर्मः। युवाम् इत्यस्य युबोध्। युवां पठतः, युवां चलतः इति वाक्यं भवेत्। पश्यन्तु, बहुवचने कथमिति। यूयम् इति आरम्भं कुर्वन्तु, यु आल् इति भवति। अन्तं कथं भवेत्? क्रियापदान्तं थ इति। यूयं पठथ, यूयं हसथ। एतादृशानि वाक्यानि बहु सुलभतया वयं स्मर्तुं शक्नुमः। इदानीम् उत्तमपुरुषवाक्यानि कथं कुर्मः? कर्तृपदमस्ति अहम् इति एकवचने। ऐ, अहं पठामि इति वाक्यान्तं भवेत्। अहं पठामि, अहं लिखामि, अहं नमामि। द्विवचनं पश्यामः, वी बोथ, वी टू इत्यस्मिन् अर्थे आवां पठावः, आवां गच्छावः। वः इति अन्तं भवति, क्रियापदस्य अन्तिमाक्षरं तथा भवेत्। इदानीं बहुवचनं पश्यामः, वयम् इत्यस्ति, अत्र मः इति। वयं गायामः, वयं पठामः, वयं लिखामः। पश्यन्तु, मः इति अन्तं भवति चेत् युष्माकं वाक्यं शुद्धं भवति। एवं बहु सुलभतया संस्कृते वाक्यानि रचयितुं भवन्तः शक्नुवन्ति। इतोपि एकं बहु सुलभ चित्रम् अहं दर्शयित्वा उदाहरणानि दास्यामि। भवन्तः एतत् चित्रं निर्माय युष्माकं प्रकोष्ठे स्थापयन्तु, सदा पश्यन्तु। संस्कृतम् अतीव सुलभं भवति। संस्कृतवाक्यनिर्माणे कोऽपि क्लेशः न भवत्येव। पश्यन्तु, अत्र वयं वाक्यनिर्माणस्य प्रपञ्चे, वाक्यनिर्माणाकाशे स्मः इति चिन्तयन्तु। आकाशे मेघाः भवन्ति, सूर्यः भवति, नक्षत्राणि अपि भवन्ति। तानि चित्राणि अहं स्वीकृतवान्। अत्र वाक्यारम्भविभागे पश्यन्तु, मेघः अस्ति, पुनः सूर्यः अस्ति, नक्षत्रमस्ति। वाक्य अन्तविभागे पश्यन्तु, तानि एव चित्राणि अथवा ते एव आकाराः सन्ति। मेघस्य आकारः, सूर्यस्य आकारः, पुनः नक्षत्रस्य आकारः अस्ति।
यदि भवन्तः सुलभतया एतत् स्मरन्ति, प्लीज मैच द शेप and the color, then you will get the correct sentence. Pashyantu, please match that color and the shape should be similar. Pashyantu atra मेघस्य आकारः पुनः वर्णः समानः भवति चेत् तादृशं वाक्यं समानं भवति. पश्यन्तु कुत्र प्रप्रथममस्ति मेघाकारः अस्ति, पुनश्च तत्र वर्णः अस्ति केसरवर्णः. द्वितीयपङ्क्तौ मेघाकारः अस्ति, तत्र नीलवर्णः अस्ति. पुनश्च तृतीयपङ्क्तौ पश्यन्तु मेघाकारः अस्ति, किन्तु अत्र वर्णः हरिद्वर्णः. इदानीम् उभयत्र वयं संयोजनं कुर्मः, तदा वाक्यं बहु शुद्धं भवति. यदि भवन्तः सः इति आरम्भं कुर्वन्ति, सा इति आरम्भं कुर्वन्ति, तत् इति आरम्भं कुर्वन्ति, वाक्यस्य अन्तं कथं भवति? ति इति वर्णयुक्त क्रियापदं तत्र भवति. किमर्थं? यथा वाक्यारम्भे मेघाकारः स्वीकृतः, पुनश्च वाक्यान्तेपि मेघाकारः भवेत्. पुनश्च मेघाकारः केसरवर्णयुक्तः अस्ति, वाक्यान्ते अपि केसरवर्णयुक्तः मेघाकारः अस्ति. पश्यन्तु छात्राः, इदानीम् अहं किं करोमि इत्युक्ते अत्र एवं स्वीकरिष्यामि, त्वम् इति स्वीकरिष्यामि. कश्चन वदति त्वं पठति इति वदति. कः दोषः भवति अत्र? त्वं पठति इत्यत्र त्वम् इति नीलवर्णयुक्तः मेघः अस्ति, किन्तु ति इति वाक्यान्ते मेघः अस्त्येव, मेघाकारः अस्ति, किन्तु वर्णः भिन्नः अस्ति. अतः अत्र संयोजनं न भवति. कथं वाक्यं परिष्कृतं कुर्मः? त्वं पठति इत्यस्य त्वं पठसि इति वयं कर्तुं शक्नुमः. नीलवर्णः अपि अस्ति, मेघाकारः अस्ति, अतः वाक्यं शुद्धं भवति. पठति इत्यस्य क्रियापदेन साकं कर्तृपदं किम् उपयोगं कुर्मः? सः अथवा सा अथवा तत्. अत्रापि केसरवर्णः युक्तः मेघाकारः अस्ति, अतः समानः भवति. एवमेव अन्यदेकम् उदाहरणं दर्शयामि. वयं पठन्ति इति कश्चन वदति. वयं पठन्ति, वाक्यं साधु अस्ति वा? न. किमर्थम् इत्युक्ते वयं पश्यन्तु उत्तमपुरुषविभागे बहुवचने अस्ति. अत्र आकारः नक्षत्राकारः अस्ति. नक्षत्राकारयुक्त क्रियापदविभागे वाक्यान्तं कथं भवति? अत्र अन्ति अपि अस्ति, थत् अपि अस्ति, मः इत्यपि अस्ति. किन्तु वयं पठन्ति इत्यत्र दोषः किमर्थम् इत्युक्ते आकारः समानः अस्ति, किन्तु वर्णः भिन्नः अस्ति. अतः समानवर्णं स्वीकुर्मः इत्युक्ते मः इति भवेत्. तदर्थमेव वयं पठामः इत्येव साधु भवति, वयं पठन्ति इति साधु न. एवं भवन्तः भिन्न भिन्न वाक्यानि रचयितुं प्रयत्नं कुर्वन्तु. आकारः समानः भवेत्, वर्णः समानः भवेत्. एवम् एकं कोष्ठकं निर्माय प्रतिदिनं पश्यन्तु. एतत् मनसि निधाय प्रथमपुरुषकर्तृपदेन साकं प्रथमपुरुषक्रियापदस्य उपयोगं कुर्मः, वाक्यं शुद्धं भवति. एवमेव प्रथमपुरुषकर्तृपदविभागे यानि पदानि सन्ति तानि पदानि वाक्यारम्भे स्वीकृत्य वाक्यस्य अन्ते एतानि एव पदानि वयं स्वीकुर्मः. प्रथमपुरुषक्रियापदानि वयं स्वीकुर्मः. एवमेव मध्यमपुरुषकर्तृपदानि वयं स्वीकृत्य मध्यमपुरुषक्रियापदानि योजयित्वा शुद्धं वाक्यं रचयामः. एवमेव उत्तमपुरुषकर्तृपदानि वयं स्वीकृत्य उत्तमपुरुषक्रियापदानि योजयित्वा शुद्धं वाक्यं रचयामः. भवन्तः सर्वेपि पुनः एकवारम् अत्र पश्यन्तु. रिक्तस्थानं पूरयत इति एकं क्रियाकलापं वयं कुर्मः. पश्यन्तु, कर्तृपदकोष्ठके कानि पदानि सन्ति, कुत्र रिक्तमस्ति इति
एवमेव क्रियापदविभागे कुत्र रिक्तमस्ति, कानि पदानि तत्र दत्तानि सन्ति पश्यन्तु। कुर्मः। अत्र प्रथमपुरुष एकवचन स्थानं रिक्तमस्ति। तत्र प्रथमपुरुष एकवचन क्रियापदं दत्तमस्ति, पठति इति दत्तमस्ति। तर्हि प्रथमपुरुष एकवचन कर्तृपदं किं भवेत्? सः, सा अथवा तत् अथवा यत्किमपि नामपदं भवेत्। पुनः द्विवचन विभागे कर्तृपदमस्ति, क्रियापदं नास्ति। क्रियापदं किं भवेत्? तौ ते ते इति कर्तृपदं यत्र वाक्ये आरम्भं कुर्मः क्रियापदं पठतः इति भवेत्। सम्यक्। बहुवचने कर्तृपदविभागे रिक्तमस्ति, क्रियापदविभागे दत्तमस्ति पठन्ति इति। अत्र कर्तृपदं किं भवेत्? ते अथवा ताः अथवा तानि अथवा बहुवचनपदानि, रामाः, बालाः, वाहनानि इत्यादि पदानि भवितुम् अत्र अर्हन्ति। मध्यमपुरुषविभागं गच्छामः। त्वम् इति कर्तृपदमस्ति, क्रियापदं किं भवेत्? पठसि इति भवेत्। पुनः पठतः इति क्रियापदविभागे अस्ति, कर्तृपदं किं भवेत्? युवां पठतः इति साधु भवति। यूयम् इति कर्तृपदमस्ति, क्रियापदं किं भवेत्? पठथ इति भवेत्। पश्यन्तु, इदानीम् उत्तमपुरुषविभागं गच्छामः। कर्तृपदे अहमिति पदमस्ति, क्रियापदं कथं भवेत्? पठामि इति भवेत्। द्विवचने रिक्तमस्ति, पठावः इति क्रियापदमस्ति, कर्तृपदं किं भवेत्? आवाम् इत्येव एकमेव पदं भवेत्, आवां पठावः। पुनः बहुवचने वयं पठामः इति साधु भवति। छात्राः एतं विषयं बहु सम्यक् अवलोकयन्तु, कोष्ठकनिर्माणं कुर्वन्तु, संस्कृतेन सम्भाषणं कर्तुं प्रयत्नं कुर्वन्तु। संस्कृतभाषा अतीव सुलभा भाषा अस्ति। यथा भवन्तः सम्भाषणप्रयत्नं कुर्वन्ति, इतोपि अधिकं भवन्तः ज्ञातुं शक्नुवन्ति। सम्भाषणेन एव संस्कृतभाषां सम्यक् ज्ञातुं वयं शक्नुमः। दोषाः भवन्तु नाम, किन्तु कोष्ठकं निर्माय कोष्ठकस्य साहाय्येन लघु लघु वाक्यानि रचयन्तु, संस्कृतं जानन्तु, अध्ययनं कुर्वन्तु। वदामि संस्कृतं, नमामि भारतं। धन्यवादः। पुनः मिलामः। शुभं भूयात्।